अथाष्टादशः सर्गः। ताम् तु शूर्पणखाम् रामः कामपाशावपाशिताम् स्वेच्छया श्लक्ष्णया वाचा स्मितपूर्वमथाब्रवीत्। कृतदारोऽस्मि भवति भार्येयम् दयिता मम, त्वद्विधानाम् तु नारीणाम् सुदुःखा सपत्नता। अनुजस्त्वेष मे भ्राता शीलवान् प्रियदर्शनः, श्रीमानकृतदारश्च लक्ष्मणो नाम वीर्यवान्। अपूर्वी भार्यया चार्थी तरुणः प्रियदर्शनः, अनुरूपश्च ते भर्ता रूपस्यास्य भविष्यति। एनम् भज विशालाक्षि भर्तारम् भ्रातरम् मम, असपत्नावरारोहे मेरुमर्कप्रभा यथा। इति रामेण सा प्रोक्ता राक्षसी काममोहिता, विसृज्य रामम् सहसा ततो लक्ष्मणमब्रवीत्। अस्य रूपस्य ते युक्ता भार्याहम् वरवर्णिनी, मया सह सुखम् सर्वान् दण्डकान् विचरिष्यसि। एवमुक्तस्तु सौमित्री राक्षस्या वाक्यकोविदः, ततः शूर्पणखीम् स्मित्वा लक्ष्मणो युक्तमब्रवीत्। कथम् दासस्य मे दासी भार्या भवितुमिच्छसि, सोऽहमार्येण परवान् भ्रात्रा कमलवर्णिनी। समर्थार्थस्य सिद्धार्था मुदितामलवर्णिनी, आर्यस्य त्वम् विशालाक्षि भार्या भवयवीयसी। एताम् विरूपामसतीम् करालाम् निर्नतोदरीम्, भार्याम् वृद्धाम् परित्यज्य त्वामेवैष भजिष्यति। को हि रूपमिदम् श्रेष्ठम् सन्त्यज्य वरवर्णिनी, मानुषीषु वरारोहे कुर्याद्भावम् विचक्षणः। इति सा लक्ष्मणेनोक्ता कराला निर्नतोदरी, मन्यते तद्वचः सत्यम् परिहासा विचक्षणा। सा रामम् पर्णशालायामुपविष्टम् परन्तपम्, सीतया सह दुर्धर्षमब्रवीत् काममोहिता। इमाम् विरूपामसतीम् करालाम् निर्नतोदरीम्, वृद्धाम् भार्यामवष्टभ्य न माम् त्वम् बहुमन्यसे। अद्ये माम् भक्षयिष्यामि पश्यतस्तव मानुषीम्, त्वया सह चरिष्यामि निःसपत्ना यथा सुखम्। इत्युक्त्वा मृगशावाक्षी मलातसदृशेक्षणा, अभ्यगच्छत्सु सङ्क्रुद्धा महोल्कारोहिणीमिव। ताम् मृत्युपाशप्रतिमामापतन्तीम् महाबलः, विगृह्य रामः कुपितस्ततो लक्ष्मणमब्रवीत्। क्रूरैरनार्यैः सौमित्रे परिहासः कथञ्चन, न कार्यः पश्य वैदेहीम् कथञ्चित् सौम्यजीवतीम्। इमाम् विरूपामसतीमतिमत्ताम् महोदरीम्, राक्षसीम् पुरुषव्याघ्रविरूपयितुमर्हसि। इत्युक्तो लक्ष्मणस्तस्याः क्रुद्धो रामस्य पश्यतः, उद्धृत्य खड्गम् चिच्छेदकर्णनासे महाबलः। निकृत्तकर्णनासा तु विस्वरम् सा विनद्य च, यथागतम् प्रदुद्रावघोरा शूर्पणखावनम्। सा विरूपा महाघोरा राक्षसी शोणितोक्षिता, ननादविविधान्नादान् यथा प्रावृषितो यदः। सा विक्षरन्ती रुधिरम् बहुधा घोरदर्शना, प्रगृह्य बाहू गर्जन्ती प्रविवेश महावनम्। ततस्तु सा राक्षससङ्घसंवृतम् खरम् जनस्थानगतम् विरूपिता, उपेत्यतम् भ्रातरमुग्रतेजसम् पपात भूमौ गगनाद्यथा शनिः। ततः स भार्यम् भयमोहमूर्च्छिता स लक्ष्मणम् राघवमागतम् वनम्। विरूपणम् चात्मनि शोणितोक्षिता शशंस सर्वम् भगिनीखरस्य सा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 18 सर्गः।